प्रथमपाठे वयम् अन्वयरचना कथं करणीया इति ज्ञातवन्तः। श्लोकद्वयस्य अन्वयरचनामपि कृतवन्तः स्मः। अस्मिन् पाठे अग्रिमेषु केषुचित् पाठेषु च वयं भगवद्गीतायाः प्रथमाध्यायस्य केषाञ्चित् श्लोकानाम् अन्वयरचनां जानीमः। भगवद्गीतायाः आरम्भं तु वयं जानीमः एव। तत्र धृतराष्ट्रः सञ्जयम् उद्दिश्य पृच्छति, धर्मक्षेत्रे कुरुक्षेत्रे समवेतायुयुत्सवः मामकाः पाण्डवाश्चैव किमकुर्वत सञ्जय इति प्रश्नं पृच्छति। तदा सञ्जयः उत्तरं वदति, तस्य वचनानि वयम् इदानीम् अन्वयरचनानिमित्तं स्वीकृतवन्तः स्मः। तत्र प्रथमः श्लोकः अस्ति, दृष्ट्वा तु पाण्डवानीकं व्यूढं दुर्योधनस्तदा आचार्यमुपसंगम्य राजा वचनमब्रवीत्। आरम्भे अस्माभिः पदविभागः करणीयः। पदविभागः एवमस्ति, दृष्ट्वा तु पाण्डवानीकं व्यूढं दुर्योधनः तदा आचार्यम् उपसंगम्य राजा वचनम् अब्रवीत्। प्रथमपाठे यथा सूचितं तथा अत्रापि वयं वाक्यविश्लेषणं कुर्मः। अस्मिन् श्लोके क्रियापदं किमस्ति? अब्रवीत् इति क्रियापदम्। प्रथमाविभक्त्यन्तानि रूपाणि कानि सन्ति तानि एकत्र आनयामः। दुर्योधनः राजा इति रूपद्वयं प्रथमाविभक्त्यन्तमस्ति। द्वितीयाविभक्त्यन्तानि रूपाणि कानि इति चेत् वचनम्, आचार्यं, पाण्डवानीकं, व्यूढम्, एवं चत्वारि द्वितीयाविभक्त्यन्तानि रूपाणि सन्ति। क्त्वान्तं ल्यबन्ताव्ययं च एकत्र आनयामः। दृष्ट्वा इति क्त्वान्तम् अव्ययमस्ति। उपसंगम्य इति ल्यबन्तम् अव्ययमस्ति। अन्यत् अव्ययं कीदृशमस्ति इति चेत् तदा तु इति अन्यत् अव्ययद्वयम् अस्ति। इदानीं क्रियापदम् उद्दिश्य प्रश्नं कुर्मः। अब्रवीत् इति क्रियापदं। कः अब्रवीत्? दुर्योधनः अब्रवीत्। अत्र दुर्योधनस्य किञ्चित् विशेषणमस्ति। विशेषणं प्राप्तव्यं चेत् कथं प्रश्नः करणीयः इति प्रथमपाठे वयं ज्ञातवन्तः। अतः प्रश्नं कुर्मः, कीदृशः दुर्योधनः? उत्तरं भवति राजा दुर्योधनः। अतः इदानीं वाक्यं भवति राजा दुर्योधनः अब्रवीत्। पुनः प्रश्नः करणीयः, राजा दुर्योधनः किम् अब्रवीत्? उत्तरं भवति राजा दुर्योधनः वचनम् अब्रवीत्। श्लोके क्त्वान्तं ल्यबन्तं वा अस्ति चेत् तस्य प्रश्नः कथं करणीयः इति पूर्वतनपाठे वयं ज्ञातवन्तः। अतः राजा दुर्योधनः किं कृत्वा अब्रवीत् इति प्रश्नः करणीयः। उत्तरं तु प्राप्यते, राजा दुर्योधनः उपसंगम्य वचनम् अब्रवीत्। उपसंगम्य इति ल्यबन्तं रूपम् अस्ति। तत् ल्यबन्तं रूपम् उद्दिश्य पुनः प्रश्नः करणीयः, कम् उपसंगम्य राजा वचनम् अब्रवीत्? उत्तरं तु प्राप्यते, आचार्यम् उपसंगम्य राजा वचनम् अब्रवीत्। अग्रे दृष्ट्वा इति एकं क्त्वान्तम् अव्ययमपि अस्ति। तद् प्राप्तव्यं चेत्
पुनः प्रश्नः करणीयः, पुनः किं कृत्वा अब्रवीत्? उत्तरं तु प्राप्यते दृष्ट्वा वचनम् अब्रवीत्। दृष्ट्वा इत्यस्ति, अतः पुनः प्रश्नः करणीयः, किं दृष्ट्वा? तस्य उत्तरं भवति पाण्डवानीकं दृष्ट्वा। अतः पाण्डवानीकं दृष्ट्वा आचार्यम् उपसंगम्य राजा वचनम् अब्रवीत् इति वाक्यं सिद्ध्यति। पुनः कीदृशं पाण्डवानीकं? व्यूढं पाण्डवानीकम्। अन्ते तु तदा इति एकम् अव्ययमस्ति। तद् उत्तरं प्राप्तुं प्रश्नः कथं करणीयः इति चेत् कदा? कदा अब्रवीत्? तदा अब्रवीत्। अतः इदानीम् अन्वितं सम्पूर्णं वाक्यं कथं भवति इति चेत् तदा व्यूढं पाण्डवानीकं दृष्ट्वा आचार्यम् उपसंगम्य राजा दुर्योधनः वचनम् अब्रवीत् इति अन्वितं वाक्यं सिद्धं भवति। एतस्य श्लोकस्य तात्पर्यं तु एवं भवति, युद्धारम्भसमये व्यूहरूपेण संस्थापितं पाण्डवानां सैन्यं दृष्ट्वा राजा दुर्योधनः गुरोः द्रोणस्य समीपं गत्वा एवं वचनम् उक्तवान्। द्वितीयं श्लोकं परिशीलयामः। श्लोकः एवमस्ति, पश्यैतां पाण्डुपुत्राणाम् आचार्य महतीं चमूं व्यूढां द्रुपदपुत्रेण तव शिष्येण धीमता। पदविभागं कुर्मः। पश्य एतां पाण्डुपुत्राणाम् आचार्य महतीं चमूं व्यूढां द्रुपदपुत्रेण तव शिष्येण धीमता। अस्य श्लोकस्य अन्वयरचनां कर्तुम् आदौ वयं वाक्यविश्लेषणं कुर्मः। अस्मिन् श्लोके क्रियापदमस्ति पश्य इति। पश्यैतां पाण्डुपुत्राणाम् आचार्य महतीं चमूम् इत्यस्ति खलु। पश्य इति क्रियापदम् अस्ति। प्रथमा विभक्त्यन्तं रूपं किम् अस्ति? वस्तुतः श्लोके प्रथमा विभक्त्यन्तं रूपं न श्रूयते। अतः तत्र त्वम् इति कर्तृपदम् अध्याहर्तव्यम्। पश्य इति क्रियापदं वदामश्चेत् तस्य कर्ता भवति त्वम् इति। अतः त्वम् इति कर्तृपदम् अध्याहर्तव्यम्। सम्बोधनप्रथमाविभक्तिरूपमस्ति आचार्य इति। द्वितीयाविभक्त्यन्तानि रूपाणि सन्ति एतां महतीं चमूं व्यूढाम् इति चत्वारि। तृतीयाविभक्त्यन्तरूपाणि त्रीणि सन्ति द्रुपदपुत्रेण शिष्येण धीमता इति। षष्ठीविभक्त्यन्तं रूपद्वयमस्ति पाण्डुपुत्राणां तव इत्येवम्। अधुना अन्वयरचनां कुर्मः। अन्वयरचनावसरे श्लोके यदि संबोधना प्रथमा विभक्त्यन्तं रूपमस्ति तर्हि तद् रूपम् आदौ स्वीकर्तव्यं। यथा अस्मिन् श्लोके आचार्य इति संबोधनमस्ति। अतः वयम् आचार्य इति रूपम् आदौ स्वीकुर्मः। तदनन्तरम् आचार्य पश्य इति क्रियापदम्। पश्य इत्युक्ते त्वं पश्य, त्वम् इति रूपम् अध्याहर्तव्यम् इति पूर्वमेव उक्तमस्ति। अनन्तरं कां पश्य, चमूं पश्य। अत्र चमूः इति स्त्रीलिङ्गशब्दः अस्ति। अतः कां पश्य इति स्त्रीलिङ्गरूपेण प्रश्नः कृतः अस्ति।
अनन्तरं केषां चमूम् उत्तरमस्ति पाण्डुपुत्राणां चमूम्। पुनः पाण्डुपुत्राणां चमूम् इत्यस्य पुनः एकं विशेषणमस्ति एतां चमूम् इति। विशेषणमस्ति चेत् कथं प्रश्नः करणीयः? कीदृशशब्दस्य प्रयोगं कृत्वा। अतः कीदृशीं चमूम् एतां चमूम्। अन्यदपि एकं विशेषणमस्ति चमूशब्दस्य, महती चमूः एषा। अतः कीदृशीं चमूम् इति प्रश्नः। उत्तरं भवति महतीं चमूम् इति। चमूम् इत्यस्य अन्यदपि एकं विशेषणमस्ति व्यूढाम् इति। अतः कथं प्रश्नः करणीयः अस्ति? पुनः कीदृशीं चमूम्। उत्तरं लभ्यते व्यूढां महतीं चमूम् इति। तदा प्रश्नः उत्पन्नः भवति, एषा चमूः केन व्यूढा अस्ति? अतः प्रश्नः केन व्यूढाम् इति। उत्तरं लभ्यते द्रुपदपुत्रेण व्यूढां चमूम् इति। द्रुपदपुत्रस्यापि विशेषणद्वयम् अस्ति। अतः द्रुपदपुत्रेण व्यूढाम् इत्यत्र पुनः प्रश्नः करणीयः, कीदृशेन द्रुपदपुत्रेण? उत्तरं लभ्यते धीमता द्रुपदपुत्रेण। धीमान् इति शब्दः, तस्य तृतीयान्तं रूपं भवति धीमता। धीमता द्रुपदपुत्रेण व्यूढाम् इति अन्वयः। पुनः प्रश्नः करणीयः, पुनः कीदृशेन? उत्तरं तु लभ्यते शिष्येण। कस्य शिष्येण? तस्य उत्तरं तु तव शिष्येण। तव शिष्यः धीमान् द्रुपदपुत्रः अस्ति दृष्टद्युम्नः। सः पाण्डवानां सैन्यं व्यूहरूपेण व्यवस्थापितवान् अस्ति इति सञ्जयः वदन्नस्ति। इदानीं सम्पूर्णं वाक्यं पुनः चिन्तयामः चेत्, तव शिष्येण धीमता द्रुपदपुत्रेण व्यूढां महतीं एतां पाण्डुपुत्राणां चमूं पश्य इति वाक्यस्य अन्वयः सिद्ध्यति। अस्य श्लोकस्य तात्पर्यम् एवं भवति, दुर्योधनः द्रोणम् उद्दिश्य वदन्नस्ति, हे आचार्य, तव धीमान् शिष्यः द्रुपदपुत्रः दृष्टद्युम्नः पाण्डवसेनायाः सेनाधिपतिः अस्ति। सः पाण्डवानां महतीं सेनां व्यूहरूपेण संस्थापितवान् अस्ति। एतां महतीं सेनां भवान् पश्यतु इति वदन्नस्ति। ततः तृतीयं श्लोकं वयं पठामः। अत्र शूरा महेश्वासा भीमार्जुनसमायुधि युयुधानो विराटश्च द्रुपदश्च महारथः। पदविभागं कुर्मः। अत्र शूराः महेश्वासाः भीमार्जुनसमाः युधि युयुधानः विराटः च द्रुपदः च महारथः। आदौ वाक्यविश्लेषणं कुर्मः। अस्मिन् श्लोके क्रियापदं किम् अस्ति? वस्तुतः क्रियापदं न दृश्यते। एतादृशप्रसङ्गेषु क्रियापदम् अध्याहर्तव्यम्। अत्र सन्ति इति क्रियापदम् अध्याहर्तव्यम्। प्रथमाविभक्त्यन्तानि रूपाणि कानि सन्ति इति चेत्, शूराः महेश्वासाः भीमार्जुनसमाः इति
त्रीणि रूपाणि सन्ति। प्रथमाविभक्त्यन्तरूपाणि एव, किन्तु एकवचनरूपाणि कानि सन्ति इति चेत् युयुधानः, विराटः, द्रुपदः, महारथः एतानि एकवचनान्तानि रूपाणि। पूर्वोक्तानि तु बहुवचनान्तानि रूपाणि। सप्तमी विभक्त्यन्तं रूपम् एकमस्ति युधि इति। अव्ययमस्ति अत्र च इति। अन्वयरचनां परिशीलयामः। क्रियापदमस्ति सन्ति, अध्याहृतं क्रियापदमस्ति। के सन्ति? महेश्वासाः सन्ति। इश्वासः इति शब्दस्य महाधनुर्धराः इत्यर्थः। कीदृशाः महेश्वासाः? शूराः महेश्वासाः। पुनः कीदृशाः? भीमार्जुनसमाः महेश्वासाः शूराः। पुनः कः अस्ति? अग्रे युयुधानः, विराटः, द्रुपदः इति एकैकस्य विषये पृच्छन् अस्ति। अतः प्रश्ननिमित्तं कः इति एकवचनस्य प्रयोगः कृतः अस्ति। पुनः कः अस्ति? युयुधानः अस्ति। पुनः कः? विराटः। पुनः कः? द्रुपदः च। द्रुपदस्य एकं विशेषणमस्ति महारथः द्रुपदः इति। अतः प्रश्नः करणीयः, कीदृशः द्रुपदः? महारथः द्रुपदः। अन्वयरचनायाम् अत्र वस्तुतः वाक्यद्वयं भवति। भीमार्जुनसमाः शूराः महेश्वासाः के सन्ति इति एकं वाक्यं। पुनः महारथः द्रुपदः विराटः च अस्ति इति अन्यत् वाक्यम्। आहत्य अन्वयकथनसमये अत्र महारथः द्रुपदः, विराटः, युयुधानः तत्सदृशाः भीमार्जुनसमाः धनुर्धराः अन्ये के सन्ति इति तस्य प्रश्नः। श्लोकस्य तात्पर्यम् एवं भवति। दुर्योधनः द्रोणाचार्यमुद्दिश्य वदन्नस्ति, हे आचार्य, अस्यां महत्यां पाण्डवसेनायां महारथः द्रुपदः अस्ति, विराटः अस्ति, युयुधानः नाम सात्यकिः अस्ति। एतत् सदृशाः भीमार्जुनसमाः, भीमेन अर्जुनेन च समानाः अन्ये शूराः धनुर्धराः के सन्ति इति प्रश्नं कुर्वन् अस्ति।